ओम श्री परमात्मने नमः। अथैकोनत्रिंशोऽध्यायः। उद्धवाच सुदुश्चरामिमां मन्ये योगचर्या मन्नात्मनः यथाञ्जसा पुमान् सिद्धे तन्मे ब्रूह्यञ्जसाच्युत। प्रायसा पुण्डरीकाक्ष युज्यन्तो योगिनो मनः विसीदन्ते समाधानान् मनो निग्रहकर्षिताः। अथात आनन्ददुग्धं पदाम्बुजं हंसास्त्रैररविन्दलोचन सुखं नु विश्वेश्वरयोगकर्मभिस्त्वन्माययामि विहितान् मानिनः। किं चित्रमच्युत तवेदशेषबन्धो दासेष्वनन्यशरणेषु यदात्मसात्त्वं यो रोचयत सा मृगैः स्वयमीश्वराणां। श्रीमत्किरीटतटपीडितपादपीठः त्वं त्वाखिलात्मदयतेश्वरमाश्रितानां सर्वार्थदं स्वकृतविद् विसृजेत को वा भजेत किमपि विस्मृतये किं वा भवेन् तव पादरजोजुषां नः। नैवोपयन्त्यपचितिं कवयस्तवेश ब्रह्मायुषापि कृतमृद्धमुदा स्मरन्तः। योऽन्तर्बहिस्तनुभृतां शुभं विधुन्वन्नाचार्य चैत्यवपुषा स्वगतिं व्यनक्ति। श्रीशुकुवाच इति युद्धवेनात्यनुरुक्तचेतसा पृष्टो जगत्क्रीडनकाशक्तिभिः गृहीतमूर्तित्रयैश्वरेश्वरो जगाद सप्रेम मनोहरस्मितः। श्रीभगवानुवाच हन्त ते कथयिष्यामि मम धर्मान् सुमङ्गलान् याच्छ्रयाचरन् मर्त्यो मृत्यु जयति दुर्जयं। कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मय्यर्पितमनश्चितो मद्धर्ममात्ममनोरथिः। देशान् पुण्यानाश्रयेत् मद्भक्तैः साधुभिः श्रितान् देवासुरमनुष्येषु मद्भक्ताचरितानि च। पृथक् सत्रेण वा मह्यं पर्वयात्रा महोत्सवान् कारयेद् गीतनृत्यादैर्महाराज विभूतिभिः। मामेव सर्वभूतेषु बहिरन्तरपावृतम् ईक्षते तात्मनि चात्मानं यथा खम्मलाशयः। इति सर्वाणि भूतानि मद्भावेन महाद्युते सभाजयन् मन्यमानो ज्ञानं केवलम् आश्रितः। ब्राह्मणे पुलकशेस्तेने ब्रह्मणर्के स्फुलिङ्गके अक्रूरे क्रूरके चैव समुद्रिकपण्डितो मतः। नरेक्ष्वभीक्षणं मदभावं पुंसो भावयतो चिरात् स्पर्धासु यातिरस्कारा साहङ्काराभियन्ति। विसृज्य स्मयमानान् स्वानदृशं व्रीडां च दैहिकीं प्रणमेद दण्डवत् भूमा वांशाण्डालगोखरं। यावत् सर्वेषु भूतेषु मद्भावो नोपजायते तावदेवम् उपासीत वाङ्मनः कायवृत्तिभिः। सर्वं ब्रह्मात्मकं तस्य विद्यात्ममनीषया परिपश्यन् उपरमेत सर्वतो मुक्तसंशयः। अयं हि सर्वकल्पानां सदृचीनो मतो मम मद्भावः सर्वभूतेषु मनोवाक्कायवृत्तिभिः। न्यायङ्गोपक्रमे ध्वंसो मद्धर्मस्योद्वाण्वपि मया व्यवसिता सम्यग् निर्गुणत्वादनाशिषः। यो यो मयि परे धर्मः कल्प्यते निष्फलाय चेत् तदायासो निरर्था स्याद् भयादेरिव सत्तमः। येषां बुद्धिमतां बुद्धिर्मनीषा च मनीषिणां यत्यसत्मृतेनेह मर्तेनाप्नोति मामृतं।
एष ते अभिता कृतस्नो ब्रह्मवादस्य संग्रहः समास व्यास विधिना देवानामपि दुर्गमः अभीक्षणस्ते गदितं ज्ञानं विस्पष्टयुक्तिमत एतद्विज्ञायमुच्येत पुरुषो नष्टसंशयः सुविवक्तं तव प्रश्नं मयेतदभिधारयेत् सनातनं ब्रह्म गुह्यं परं ब्रह्मादिगच्छति या एतन्मम भक्तेषु सम्प्रदद्यात् सुपुष्कलं तस्याहं ब्रह्मदायस्य ददाम्यात्मानमात्मना य एतत् समधीति पवित्रं परमं शुचिः सा पूयेता हर हर मां ज्ञानदीपेन दर्शयन् या एतत् श्रद्धया नित्यमग्रा शृणुयान्नरः मयि भक्तिं परां कुर्वन् कर्मभिर्नं स्वबध्यते अभ्युद्भव त्वया ब्रह्मो सखे समवधारितम् अपि ते विगतो मोहाशोकशासौ मनोभवः नैतत्त्वादाम्बिकाय नास्तिकाय शठाय च अशुश्रूषोर्भक्ताय दुर्विनीताय दीयताम् एतैर्दोषैर्विहीनाय ब्राह्मणाय प्रियाय च साधवे शुचये ब्रूयाद् भक्तिस्याक्षुदयोषिताम् नैतद्विज्ञाय जिज्ञासोर्ज्ञातव्यमवस्थिते पीत्वा पीयूषमृतं पातव्यं नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे यावनर्थो नृणां तात तावांस्तेयं चतुर्विधा मर्तो यदा त्यक्तसमस्तकर्माणि निवेदितात्मा विचिकीर्षितो मे तदाद्भुतत्वं प्रतिपद्यमानो मयात्मभूयाय च कल्पते वै श्रीशुकुवाच स एवम् आदर्शितयोगं मार्गं यस्तदोत्तमश्लोकवचो निशम्य बद्धाञ्जलिप्रीत्युपरुद्धकण्ठो न किञ्चिदूचे अश्रुपरिप्लुताक्षः विष्टभ्यचित्तं प्रणयावघूर्णं धैर्येण राजन् बहुमन्यमानः कृताञ्जलिप्राह यदुप्रवीरं शीर्षा स्पृशंस्तचरणारविन्दम् उद्धवाच विद्रावितो मोहमदान्धकारो या आश्रितो मे तव सन्निधानात् विभावसोः किं नु समीपगं विभावसो किं नु समीपगस्य शीतं तमोभिः प्रभवन्त्यजाद्य प्रत्यर्पितो मे भवतानुकम्पिना भृत्याय विज्ञानमयः प्रदीपः हित्वा कृतज्ञस्तव पादमूलं को वन्यत् सम्याक्षरणं त्वदीयम् विकृणस्य मे सुदृढस्नपास्नेहपाशो दासारवृष्णयन्धकसात्वतेषु प्रसारितः सृष्टिविवृद्धये त्वा स्वमायया ह्यात्मसुबोधयेति न नमोऽस्तु ते महायोगिन् प्रपन्नं अनुसाधि मां यथा त्वच्चरणाम्भोजे रतिः स्यादनपायिनी श्रीभगवानुवाच गक्षोद्भयो मयादिष्टो बदर्याख्यं ममाश्रमं तत्र मत्पादतीर्थो देशनानोपस्पर्शनैः शुचिः ईक्षयालकनन्दाया विधूताशेषकल्मखः वसानो वल्कलान्यङ्गवन्यभुक्सुखनिःस्पृहः तितिक्षुर्धुन्द्रमात्राणां सुशीलः संयतेन्द्रियः शान्तः समाहितधिया ज्ञानविज्ञानसंयुक्ता मत्तो अनुशिक्षितं यत्ते विविक्तम् अनुभावयन् मय्यावेशितवाक्चित्तो मद्धर्मनिरतो भव अतिव्रज्य गतिस्तिस्रो मामेष्यसि ततः परं श्रीशुकुवाच
सैव मुक्तो हरिमेधसोद्धवः प्रदक्षिणं तं परिसृत्य पादयोः शिरोनिधायाश्रुकलाभिराद्रधीः न्यसिञ्च द्वन्द्वपरो अपक्रमे सुदुत्सत्यज स्नेहवियोगकातरो न शक्नुमस्तं परिहातुमातुराक्रक्षं ययो मूर्धनि भर्तपादुके बिभ्रन्नमस्कृत्य ययौ पुनः पुनः ततस्तमन्तर्हृदि सन्निवेश्य गतो महाभागवतो विशालां यथोपदिष्टां जगदेकबन्धुना तपः समस्थाय हरेरगाद्गतिं यः एतदानन्दसमुद्रसंवृतं ज्ञानामृतं भागवताय भासितं कृष्णेन योगेश्वरसेविताङ्घ्रिणा सच्छ्रद्धया सेव्य जगत् विमुच्यते भवभयम् अपुहन्तं ज्ञानविज्ञानसारं निगमकृतकुजहने भृङ्गवद्वेदसारम् अमृतम् उदधितश्चापाय यद्भृत्यवर्गान् पुरुषं रसगमाद्यं कृष्णसंज्ञं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे 39 बोले वृंदावन बिहारी लाल जी की जय। अथ 30 राजोवाच ततो महाभागवत उद्धवे निर्गते वनं द्वारवत्यां किं करोदो भगवान् भूतभावनः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभा प्रेयसीं सर्वनेत्राणां तनुषा कथमत्यजत् प्रत्याकृष्टुं नयनमबलां यत्र लग्नं न सेकुः कर्णाविष्टं न सरति ततो यत् सतात्मात्मलग्नं यक्षिर्वाचां जनयति रतिं किं नु मानं कवीनां दृष्ट्वा जिष्णुर्युधिरथगतं यच्च तत्साम्यमीयुः ऋषिर्वाच दिवि भुवन्त्यरीक्षे च महोत्पातान् समुत्थितान् दृष्ट्वासीनान् सुधर्मायां कृष्णः प्राहयदूनिदम् एते घोरा महोत्पाता द्वारवत्यां यमकेतवः मुहूर्तमपि न स्थेयमत्र नो यदुपुङ्गवाः स्त्रियो बालाश्च वृद्धाश्च शङ्खोद्धारं व्रजन्त्वितः वयं प्रभासं यास्यामो यत्र प्रत्यक्सरस्वती तत्राविषिञ्च शुचये उपोष सुसमाहिता देवताः पूजयिष्यामः स्नपन्नालेपनार्हणैः ब्राह्मणास्तु महाभागान् कृतस्वस्त्येना वयं गोभूहिरण्यवासोभिर्गजास्वरथवेश्मभिः विधिरेष हरिष्ट्रघ्नो मङ्गलायनमुत्तमं देवद्विजगवां भूता भूतेषु परमो भवः इति सर्वे समाकर्ण यदुवृद्धा मधुद्विषः तथेति नोभिरुत्तीर्य प्रभासं प्रययुरथैः तस्मिन् भगवतादिष्टं यदुदेवेन यादवाः चक्रुः परमया भक्त्या सर्वश्रेयोपगृहीतं ततस्तस्मिन् महापानं पपूर्मयेरेयकं मधु दिष्टविभ्रंसिधियो यद्द्रवैर्भ्यस्यते मतिः महापानाभिमत्तानां वीराणां दृप्तचेतसां कृष्णमायाविमूढानां सङ्घर्षः सुमहानभूत् युयुधु क्रोधसंरब्धा वेलायामाततायिनः धनुर्भिर्रसभिर्भल्लैर्गदाभिस्तोमरश्रिभिः
पताकैरथकुञ्जरादिभिः खरोष्ट्रगोभिर्महिषैर्नरैरपि मिताः समेत्या स्वतरैः सुदुर्मदा न्यहन्नच्छरदैरद्भिरिदिवां वने प्रद्युम्नसाम्बो युधिरूढमत्सरा वक्रूरभोजावनरुद्धसात्यकी सुभद्रसङ्ग्रामजितौ सुदारुणौ गदौ सुमित्रासुरथौ समीयतुः अन्ये च ये वै निषठोल्मुखादयः सहस्रजिच्छज्जिद्भानुमुख्या अन्योन्यमासाद्य मदान्धकारिता जग्मुर्मुकुन्देन विमोहिता वृषम् दासारवृष्णयन्दकभोजसात्वता मधुर्बुधा पातुरसुरसेना विसर्जनः कुकुरः कुन्तयस्य मिथस्ततस्ते अथ विसृज्य सौहृदम् पुत्राय युध्यन् पृथिवीर्भ्रातृभिश्च स्वस्त्रीत्य दौहित्रपितृव्यमातुलैः मित्राणि मित्रैः सुहृदं सुहृद्भिर्ज्ञातिनस्त्वज्ञातयैव मूढा सरेषु क्षीयमाणेषु भज्यमानेषु धन्वसु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जहुरेरकाः ताः वज्रकल्पाः भवन्परिघा मुष्टिनावृताः जघ्नुर्दिशस्ते कृष्णेन वार्यमाणास्तु तं च ते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन्नापन्नाततायिनः अथ तावपि संक्रुद्धावोद्यम्य कुरुनन्दन एरकामुष्टिपरिघौ चरन्तो जघ्नतुर्युधि ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धा क्रोधः क्षयं निन्निवैणवो अग्निर्यथा वनम् एवं नष्टेषु सर्वेषु कुलेषु शेषु केशवः अवतारितो भुवो भार इति मेने अवशेषितः रामः समुद्रवेलायां योगमास्थाय पौरुषम् तत्याज लोकं मानुष्यं संयोज्यात्मानमात्मनि न रामनिर्याणमालोक्य भगवान् देवकीसुतः निशसाद धरोपस्थे तूष्णीमासाद्य पिप्पलम् बिभ्रच्चतुर्भुजं रूपं भ्राजिष्णु प्रभया स्वया दिशो वितिमिराः कुर्वन् विधूम इव पावकाः श्रीवत्साङ्कं घनश्यामं तप्तहाटकवर्चसं कौसेयाम्बरयुग्मेन परिवीतं सुमङ्गलम् सुन्दरस्मितवक्त्राजं नीलकुन्तलमण्डितं पुण्डरीकाभिरामाक्षं स्फुरन्मकरकुण्डलं कटिसूत्रब्रह्मसूत्रकिरीटकटकाङ्गदैः हारनूपुरमुद्राभिः कौस्तुभेन विराजितं वनमालापरीताङ्गं मूर्तिमद्भिर्निजायुधैः कृत्वोरौ दक्षिणे पादम् आसीनं पङ्कजारुणं मूसलावशेषायः खण्डकृते श्रुलुब्धकोजरा मृगास्याकारं तच्चरणं विव्याधमृगशङ्कया चतुर्भुजं तं पुरुषं दृष्ट्वा साकृतकिल्बिषः भीतः पपाद शिरसा पादयोरसुरद्विषः अजानता कृतमिदं पापेन मधुसूदन क्षन्तुमर्हसि पापस्य उत्तमश्लोकमेनघ यस्यानुस्मरणं नृणाम् अज्ञानध्वान्तनाशनं वदन्ति तस्य ते विष्णो मया साधु कृतं प्रभो तन्मासु जहि वैकुण्ठ पापमानं रगलुब्धकं
यथा पुनरहं त्वेयं न कुर्यां सदतिक्रमम् यस्यात्मयोगरचितं न विदुर्विरिञ्चो रुद्रादयोऽस्य तनया गतयो गिरां ये त्वन्मायया पिहितदृष्टस्य एतदञ्च किं तस्य ते वयं सद्गतयो गृणीमः। श्रीभगवानुवाच मा भैर्जरे त्वमुत्तिष्ठितकाम एष कृतो हि मे याहि त्वं मदनुज्ञातः स्वर्गं सुकृतिनां पदम् इत्यादिष्टो भगवता कृष्णेनेक्षाक्षशरीरिणा त्रिः परिक्रम्य तं नत्वा विमानेन दिवं ययौ दारुकः कृष्णपदवीमन्वीक्षन्नधिगम्यतां वायुं तुलसीकामोदमाग्रायाभिमुखं ययौ तं तत्र तिग्मद्युभिरायुधैर्वृतं हस्तस्थमूले कृतकेतनं पतिं स्नेहप्लुप्तात्मा निपपात पादयोरथादवप्लुप्त्य सभास्वलोचना अपश्यत त्वच्चरणाम्बुजं प्रभो दृष्टिं प्रनष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशायामुडुपे प्रनष्टे इति ब्रुवति सुते वैरतो गरुणलाञ्छना खमुत्पपात राजेन्द्र शाश्वतभक्ष उदीक्षतः तमन्नवगच्छन् दिव्यानि विष्णुप्रहरणानि च तेनातिविस्मितात्मानं सूतमाहजनार्दनः गच्छद्वारवतीं सूतज्ञातीनां निधनं मिथः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्दशां द्वारकायां च न स्थेयं भवद्भिश्च स्वबन्धुभिः मया त्यक्ता यदि पुरीं समुद्रः प्लावयिष्यति स्वं परिग्रहं सर्वे आदाय पितरौ च न अर्जुनेनावितः सर्व इन्द्रप्रस्थं गमिष्यथ त्वं तु मद्धर्ममास्थाय ज्ञाननिष्ठ उपेक्षका मन्मायारचनामेतां विज्ञायोपशमं व्रज इति युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ शीर्ष्णर्युपाधाय दुर्मनाः प्रययौ पुरीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कंदे 300 बोली वृंदावन बिहारी लाल जी की जय। अथ 300 श्री शुकुवाच अथ तत्रागमत ब्रह्मा भवान्या च समं भवा महेन्द्र प्रमुखा देवा मुनया स प्रजेश्वराः पितरः सिद्धगन्धर्वा विद्याधरमहोरगाः चारणाः यक्ष रक्षांसि किन्नर अप्सरसो द्विजा द्रष्टुकामा भगवतो निर्याणं परमोत्सुकाः गायन्तश्च गृह्णन्तश्च सौरेः कर्माणि जन्म च वावृषो पुष्पवर्षाणि विमानावलिभिर्नभा कुर्वन्तः संकुलं राजन् भक्त्या परमया युताः भगवान् पितामहं वीक्ष्य विभूतिरात्मनो विभु संयोज्यात्मनि चात्मानं पद्मनेत्रेण मीलयत् लोकाभिरामं स्वतनुं धारणाध्यानमङ्गलं योगधारणयाग्नेया दग्ध्वा धामा विशत्स्वकम् दिवि दुन्दुभयो नेदुपेतुः सुमनसश्चखात् सत्यं धर्मो धृतिर्भूमे कीर्तिः श्रीश्चानु तं ययुः देवादयो ब्रह्ममुख्यानाभिसन्तं स्वधामनि अविज्ञात गतिं कृष्णं तदृशाति विस्मिताः सौदामन्या यथाकाशे यान्त्याहित्वा भ्रमण्डलं
गतिर्ना लक्ष्यते मर्त्यैस्तथा कृष्णस्य दैवतैः ब्रह्मरुद्रादयस्ते तु दृष्ट्वा योगगतिं हरेः विस्मितास्तां प्रशंसन्तः स्वं स्वं लोकं ययुस्तदा राजन्परस्य तनुभृजननाप्ययेहा मायाविडम्बनमवेहि यथा नटस्य सृष्ट्वात्मनेदमनुविश्य विहृत्य चान्ते संहृत्य चात्ममहिमोपरतः सास्ते मर्तेन यो गुरुसुतं यमलोकनीतं त्वां चानयच्छ प्रणदः परमाश्रदग्धं जिज्ञे अन्तकान्तकमपि समसावनीसा किं स्वावनेश्वरनयन् मृगयुं सदेहं तथाप्यशेषस्थितिसम्भवाप्ययेष्वनन्यहेतुर्यदशेषशक्तिदृक् नैक्षत्यव्रणेतुं पुरत्र शेषितं मर्तेन किं स्वस्थगतिं प्रदर्शयन् य एतां प्रातरुत्थाय कृष्णस्य पदवीं परां प्रयतः कीर्त्यदेद्भक्त्या तामेवान् प्रोद्यनुत्तमां दारुको द्वारकामेत्य वसुदेवोग्रसेनयोः पतित्वा चरणावस्त्रण्यसिञ्चत् कृष्णवीक्षुतः कथयामास निधनं वृष्णीनां कृतस्नुषो नृप तच्छ्रुत्वोद्विग्नहृदया जनः शोकविमूर्छिताः तत्र स्म त्वरिता जग्मुः कृष्णविश्लेषविह्वलाः व्यसवासीरते यत्र ज्ञातयोऽग्नन्तयाननं देवकी रोहिणी चैव वसुदेवस्तथा सुतौ कृष्णरामावपश्यन्तः शोकार्ता विजहुः स्मृतिं प्राणांस विजहुस्तत्र भगवद्विरहातुराः उपगुह्य पतिंस्तात चितामारुरुः स्त्रियः रामपत्न्यस्य तद्देहम् उपगुह्यामग्निमाविशन् वसुदेवपत्यन्त तद्गात्रं प्रद्युम्नादीन् हरेस्नुषाः कृष्णपत्न्यो अविशन्नग्निं रुक्मणीत्याद्यास्तदात्मिकाः अर्जुनः प्रेयसः सख्यो कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीतैः सदुक्तिभिः बन्धूनां नष्टगोत्राणाम् अर्जुनः साम्प्रदायिकं हतानां कारयामास यथा वदनुपूर्वशः द्वारकां हरिणां त्यक्त्वा समुद्रोप्लावयच्छलात् वर्जयित्वा महाराज श्रीमद्भगवदालयं नित्यं सन्निहितस्तत्र भगवान् मधुसूदनः स्मृताशेषा शुभहरं सर्वमङ्गलमङ्गलं स्त्रीबालवृद्धानादाय हतशेषान् धनञ्जयः इन्द्रप्रस्थं समावेश्य वज्रं तत्राभ्यसेचयत् श्रुत्वां सुहृद्वधं राजन् नर्जुनान्ते पितामहाः त्वां तु वंशधरं कृत्वा जग्मुः सर्वे महापथम् यैतद्देवदेवस्य विष्णोः कर्माणि जन्म च कीर्तये श्रद्धया मर्त्या सर्वपापैः प्रमुच्यते इत्थं हरेर्भगवतो रुचिरावतार वीर्याणि बालचरितानि च सन्तमानि अनयन्त्र चेह च श्रुतानि गृह्णन् मनुष्यो भक्तिं परां परमहंसगतौ लभेत इति श्रीमद्भागवते महापुराणे वैशाखिक्यामष्टादशसहस्रां पारमहंस्यां संहितायाम् एकादशस्कन्धे 31 बोले वृंदावन बिहारी लाल जी की जय। ओम नमो भगवते वासुदेवाय।
श्रीमद्भागवत महापुराणं द्वादशस्कन्धा अथ प्रथमोऽध्यायः। राजोवाच स्वधामुन्गते कृष्णे यदुवंशे विभूषणे कस्य वंशोऽभवत् पृथिव्याम् एतत्ताचक्ष्व मे मुने। श्रीशुकुवाच योऽन्त्यः पुरञ्जयो नाम भाव्यो वाहृद्रथो नृप तस्यामात्यस्तु शुनको हत्वा स्वामिन्नमात्मजम् प्रद्योतसंज्ञं राजानं कर्ता यत्पालकः सुतः विशाखयूपस्तत्पुत्रो भविता राजकस्ततः नन्दिवर्धनस्तत्पुत्रा पञ्चप्रद्योतना इमे 3800 भोक्ष्यन्ति पृथिवीं नृपाः। शिशुनागस्ततो भाव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मा तस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विदिशारः सुतस्तस्या जातशत्रुर्भविष्यति दर्भकस्तत्सुतो भावी दर्भकस्याजया स्मृतः नन्दिवर्धन आजेयो महानन्दी सुतस्तथा शिशुनागादशैवैते षष्ट्युत्तरशतत्रयं समां भोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठा कलौ नृपाः महानन्दी सुतो राजन् शूद्रीगर्भोद्भवो बली महापद्मपति कश्चिन्नन्दः क्षत्रविनाशकृत् ततो नृपा भविष्यन्ति शूद्रप्रायास्त्वधार्मिकाः सा एकक्षत्रां पृथिवीम् अनुलङ्घितः शासना शासिष्यति महापद्मो द्वितीय इव भार्गवा तस्य चाष्टौ भविष्यन्ति सुमाल्य प्रमुखा सुताः या इमां भोक्ष्यन्ति महीं राजानः स्म शतं समाः। नवनन्दान् द्विजः कश्चित् प्रपन्नानुद्धरिष्यति तेषां भावे जगति मौर्यां भोक्ष्यन्ति वै कलौ स एव चन्द्रगुप्तं वै द्विजौ राज्येऽभिषेक्ष्यति तत्सुतो वारिसारस्तु ततश्चाशोकवर्धना सुयसा भविता तस्य संगता सुयसः सुता शालिशुकस्ततस्तस्य सोमशर्मा भविष्यति स तद्धन्वा ततस्तस्य भविता तद्बृहद्रुतः मौर्या हेते दशनृपाः 37 समाभोक्ष्यन्ति पृथिवीं कलौ कुरुकुलोद्वः हत्वा बृहद्रथं मौर्यं तस्य सेनापतिः कलौ पुष्यमित्रस्तु शुङ्गाः स्वयं राजं करिष्यति अग्निमित्रस्ततस्तस्मात् सुज्येष्ठो अथ भविष्यति वसुमित्रो भद्रकस्य पुलिन्दो भविता तथा ततो घोषासु तस्मात् वज्रमित्रो भविष्यति ततो भागवतस्माद् देवभूतिरितः श्रुता शुङ्गादशैते भोक्ष्यन्ति भूमिवर्षशताधिकं ततः कण्वानियं भूमिर्यास्यत्यल्पगुणान् नृप शुङ्गं मत्वा देवभूतिं कण्वोऽयमात्यस्तु कामिनम् स्वयं करिष्येते राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रस्तस्य नारायणः सुता नारायणस्य भविता सुशर्मा नाम विश्रुता काण्वायना इमे भूमिं 4 5 च शतानि 3 भोक्ष्यन्ति वर्षाणां च कलौ युगे हत्वां काण्वं सुशर्माणं तद्भृत्यो वृषलो बली गां भोक्ष्यत्ययज्ञजातीयः कश्चित् कालं सत्तमः कृष्णनामाथ तद्भ्राता भविता पृथिवीपति श्रीशान्तकर्णस्तत्पुत्रः पौर्णमासस्तु तत्पुनः लम्बोदरस्तु तत्पुत्रस्तु तस्माक्षी विलको नृपा मेघस्वातिस्य विलकादटमानस्तु तस्य च अनिष्टकर्मा हालेयस्तलकस्तस्य चात्मजा पुरीशभीरुस्तत्पुत्रस्ततो राजा सुनन्दनः चकोरो बहवो यत्र शिवस्वातिरिन्दमः तस्यापि गोमतीपुत्र पुरीमान् भविता तथा मेधशिरा शिवस्कन्धो यज्ञश्रीः तत्सुतस्तथा
विजयस्तत्सुतो भाव्यश्चन्द्रविज्ञः सलोमधि एते त्रिंशन्नृपतयश्चत्वार्यब्धशतानि च षट्पञ्चाशच्च पृथिवीं भोक्ष्यन्ति कुरु नन्दन सप्ताभिरा आविभृत्या दशगर्दभिनो नृपाः कंकाः षोडश भूपाला भविष्यन्त्यतिलोलुपाः ततोष्टो यमुना भाव्या चतुर्दश तुरुष्कुकाः भूयो दश गुरुण्डाश्च मौनाः एकादशैव च एते भोक्ष्यन्ति पृथिवीमो दशवर्षशतानि च नवाधिकां च नवतिं मौना एकादशक्षितिं भोगयन्त्यब्दुशतान्यङ्गत्रीणि तैः संस्थिते तथा किलिकिलायां नृपतयो भूतदन्नन्दोऽथ वङ्गिरे शिशुनन्दिश्च तद्भ्राता यशो नन्दिः प्रवीरका इत्येते वर्षशतं भविष्यन्त्यधिकानि षट् तेषां त्रयोदशसुता भवितारस्य बाह्लिकाः पुष्पमित्रोऽथ राजन्यो दुर्मित्रो वस्य तथैव च एककाला इमे भूपा सप्तान्ध्रा सप्तकोसलाः विदुरपतयो भाव्या निषधास्तत्र एव हि मागधानां तु भविता विस्फूर्जिः पुरञ्जया करिष्यत परो वर्णान् पुलिन्दयदुमद्रकान् प्रजाश्चाब्रह्मभूयिष्ठा स्थापयिष्यति दुर्मते वीर्यमानछत्रमुत्साद्य पद्मवत्यां स वै पुरी अनुगङ्गामा प्रयागं गुप्तां भोक्ष्यति मेदिनीं सौराष्ट्रावन्त्याभिराश्च शूरार्बुदमालवाः वृत्तादिजा भविष्यन्ति शूद्रप्राया जनाधिपाः सिन्धोस्तटं चन्द्रभागां कौन्तीं काश्मीरमण्डलं भोक्ष्यन्ति शूद्राव्रात्याद्या म्लेच्छाश्चाब्रह्मवर्चसः तुल्यकाला इमे राजन् म्लेच्छ प्रायाश्च भूभृतः एते अधर्मान्वृतपराः फल्गुदास्तीव्रमन्यवः स्त्रीबालगोद्विजघ्नाश्च परदारधनादृताः उदितास्तमितप्राया अल्पसत्त्वाल्पकायुषः असंस्कृता क्रियाहीना रजसा तमसावृतः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदास्तक्षीलाचारवादिनः अन्योन्यतो राजभिश्च क्षयं यास्यन्ति पीडिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे प्रथमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ द्वितीयोऽध्यायः। श्रीशुकवाच ततश्चानुदिनं धर्मः सत्यं शोषं क्षयादमा कालेन बलिना राजन् नङ्क्ष्यन्त्यायुर्बलं स्मृतिवित्तमेव कलो नृणां जेनमाचरुणोदया धर्मन्यायव्यवस्थायां कारणं बलमेव हि दाम्प्यते अभिरुचिर्हेतुर्मायैव व्यावहारिके स्त्रीत्वे पुंसत्वे च हि रतिर्विप्रत्वे सूत्रमेव हि लिङ्गमेवाश्रमख्याता वन्योन्यापत्तिकारणम् अवृत्त्याः न्यायदौर्बल्यं पाण्डित्ये चापलं वचः अनाढ्यवतैवा साधुत्वे दम्भ एव तु स्वीकार एव चोद्वाहे स्नानमेव प्रसादनं दूरे वार्ययनं तीर्थं लावण्यं केशधारणम् उदरं भरता स्वार्था सत्यत्वे धाष्टमेव हि दाक्ष्यं कुटुम्बभरणं यशोऽर्थे धर्मसेवनम् एवं प्रजाभिर्दुष्टाभिराकीर्णे क्षितिमण्डिले ब्रह्मविटक्षत्रशूद्राणां यो बली भविता नृप प्रजा हि लुब्धैराजन्निर्घृणैर्दस्युधर्मभिः आच्छिन्नदारद्रविणा यास्यन्ति गिरिकाननं शाकमूलामिषक्षौत्रफलपुष्पा
पुष्पाष्टिभोजना अन्नावृष्टा विनक्ष्यन्ति दुर्भिक्षकरपीडिताः शीतावातातप्रावृढहिमैरन्योन्यतः प्रजा क्षुद्रव्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया क्षुद्रव्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया 30 वर्षाणि परमायुः कलौ नृणां चीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदपथे नृणां पाखण्डप्रचुरे धर्मे दस्यु प्रायेषु राजसु चौर्यानृतव्रथा हिंसा नानावृत्युस्य वैन्द्रसु शूद्रप्रायेषु वर्णेषु क्षागप्रायेषु धेनुषु ग्रहप्रायेषु आश्रमेषु यौनप्रायेषु बन्धुषु अणुप्रायासु औषधीषु समीप्रायेषु स्थासनुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलौ गतप्राये जने तु खरधर्मिणि धर्मत्राणाय सत्त्वेन भगवान् अवतरिष्यति चराचरगुरुर्विष्णुरीश्वरस्याखिलात्मनः धर्मत्राणाय साधूनां जन्मकर्माप्यनुत्तये सम्भलग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशसः कल्की प्रादुर्भविष्यति अश्वमासुगमारुह्य देवदत्तं जगत्पतिः असिना असाधुदमनम् अष्टैश्वर्यगुणान्वितः विचरन्नाशुना क्षोण्या हयेना प्रतिमद्युतिः नृपलिक्षिंशदो दस्यून्कोटिशो निहनिष्यति अथ तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेवाङ्गरागाति पुण्यगन्धानिलस्पृशां पौरजानपदानां वै अतेष्व अखिलदस्य शुः तेषां प्रजा विसर्गस्य स्थविष्टः सम्भविष्यति वासुदेवे भगवती सत्त्वमूर्तौ हृदि स्थिते यदावतीर्णो भगवान् कल्किर्धर्मपतिर्हरि कृतं भविष्यति तदा प्रजासु तिष्य सात्विकी यदा चन्द्रस्य सूर्यस्य तदा तिष्य बृहस्पति एकरासौ समेष्यन्ति तदा भवति तद्कृतं ये अतीता वर्तमाना ये भविष्यन्ति च पार्थिवाः ते तौद्देशतः प्रोक्ता वंशीया सोमसूर्ययोः आरभ्य भवतो जन्म यावन्नन्दाविशेषणम् एतद्वर्षसहस्रं तु 115 सप्तर्षीणां तु यो पूर्वौ दृश्येते उदितौ दिवि तस्योतु मध्ये नक्षत्रं दृश्यते यत् समं निशि तेनैते ऋषयो युक्त्यास्तिष्ठन्त्यब्दशतं नृणाम् ते त्वदीये द्विजाकाले अधुना चाश्रिता मघा विष्णोर्भगवतो भानुर्कृष्णाख्यो वसौ दिवङ्गतः तदा विशतकलिर्लोकं पापे यद् रमते जनः यावत् सपादपद्याभ्यां स्पृशन्नास्ते रमापतिः तावत् कलिर्वै पृथिवीं पराक्रान्तुं न चाशकत् यदा देवर्षया सप्तमघासु विचरन्ति तदा प्रवृत्तस्तु कलिर्द्वादशाब्दशतात्मकः यदा मखाभ्यो यास्यन्ति पूर्वाषाढां महर्षया तदानन्दात् प्रभृत्येष कलिर्वृद्धिं गमिष्यति यस्मिन् कृष्णो दिव्यं यातस्तस्मिन्नेव तदाहनिः प्रतिपन्नं कलियुगम् इति प्राहुर्पुराविदः दिव्याब्दानां सहस्रान्ते चतुर्थे तु पुनः कृतं
भविष्यन्ति यदा नृणां मन आत्मप्रकाशकम् इत्येष मानवो वंशो यथा संख्यायते भुवि तथा विटशूद्रविप्राणां ज्ञातास्ता गेया युगे युगे एतेषां नाम लिङ्गानां पुरुषाणां महात्मनां कथामात्रावशिष्टानां कीर्तिरेव स्थिता भुवि देवापि सन्ततुर्भ्राता मरुश्चेक्ष्वाकुवंशजः कलापग्रामाशास्ते महायोगबलान्वितौ ताविहत्यैव कलेरन्ते वासुदेवानुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववत् प्रथयिष्यता कृतं त्रेता द्वापरं च कलिष्येति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते राजन्येते मया प्रोक्ता नरदेवास्तथा परे भूमौ ममत्वं कृत्वान्ते हित्वे मां निधनं गतः क्रमीविड्भस्मसंज्ञाते राजनाम्नोऽपि यस्य च भूतदृक् तत्कृते स्वार्थं किं वेद निरयो यता कथं सेयं खण्डाभू पूर्वैर्मे पुरुषैर्धता मत्पुत्रस्य च पौत्रस्य मत्पूर्वावंशजस्य वा तेजो अवन्नमयं कायं गृहीत्वात्मतया बुधा मही ममतया शोभयित्वान्ते अदर्शनं गता ये ये भूपतयो राजन् भुज्यन्ति भुवमोजसा कालेन ते कृताः सर्वे कथामात्राः कथासु च इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे द्वितीयोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ तृतीयोऽध्यायः। श्रीशुकवाच दृष्ट्वात्मनि जये व्यग्रान् नृपान् सति भूरिं अहो मां विजिगीषन्ति मृत्योः क्रीडनका नृपाः कामयेष नरेन्द्राणां मोगास्याद् विदुषामपि येन फेनोपमे पिण्डे येति विस्रम्भिता नृपाः पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रिणा तथा सचिव पौराप्तकरीन्द्रानस्य कण्टकान् एवं क्रमेण जेष्यामः पृथ्वीं सागरमेखलाम् इत्याशाबद्धहृदयान्ना पश्यन्ते अन्तिकेऽन्तकम् समुद्रावरणा जित्वा मां विसन्त्यब्धिमोजसा कियदात्मजयस्यैतन्मुक्तिरात्मजये फलं यां विसृज्यैव मनवस्तत्सुतास्य कुरुद्वः गता यथा गतं युद्धे तां मां जेषयन्तबुद्धया मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः जायते हसतां राज्ये ममताबद्धचेतसां ममैवेहं मही कृतस्नाम्नातमूढेति वादिनः स्पर्धमानामिथोघ्नन्ति म्रियन्ते मत्कृते नृपाः पृथुपुरुरवागाधिर्नहुषो भरतोऽर्जुनः मान्धाता सगरो राम खट्वाङ्गो धुन्धुहा रघु तृणबिन्दुर्ययातिश्च सरयाति सन्तनुर्गयः भगीरथा कुवलयश्वासा ककुस्थोन्नैषधो नृगा हिरण्यकशिपुर्वृत्तो रावणो लोकरावणः नमुचि सम्भरो भौमो हिरण्याक्षोऽथ तारकः अन्येषा बहवो दैत्या राजानो ये महेश्वराः सर्वे सर्वविदाः शूरा सर्वे सर्वजितो जिताः ममतां मयि अवर्तन्त कृत्वोच्चैर्मर्तधर्मिणः कथावशेषा कालेन हे कृतार्थाः कृता विभो कथा इमास्ते कथितां महीयसां विताय लोकेषु यशा परेयुषां विज्ञानवैराग्यविवक्षया विभो वचो विभूतिर्न तु पारमार्थ्यम् यस्तु तमश्लोकगुणानुवादा सङ्गीयते शृण्वमङ्गलघ्नातमेव नित्यं शृणुयादभीक्ष्णं कृष्णेमलां भक्तिमभीप्समानः राजोवाच कीनोपायेन भगवन् कलिर्दोषान् कलौ जनाः
विधमिष्यन्त्योपचितांस्तन्मे ब्रूहि यथा मुने। युगानि युगधर्मस्य मानं प्रलयकल्पयोः कालस्य स्वरूपस्य गतिं विष्णोर्महात्मना। श्रीशुकुवाच कृते प्रवर्तते चतुष्पात् जनैर्धृतः सत्यं दया तपोदानम् इति पादा विभो नृप। सन्तुष्टाः करुणा मैत्राः शान्ता दान्तास्तितिक्षवः आत्मा रामा समुद्रशा प्रायसा श्रमणा जनाः। त्रेतायां धर्मपादानां तुर्यांशो हीयते शनैः अधर्मपादैर्निरतिहिंसा सन्तोषविग्रहैः। तदा क्रिया तपोनिष्ठा नातिहिंसा न लम्पटाः त्रैवर्गिकास्त्रयीवृद्ध्या वर्णा ब्रह्मोत्तरा नृप। तपा सत्य दया दानेश्वरदं रसति द्वापरे हिंसा तुष्ट्यनृतद्वेषैर्धर्मस्याधर्मलक्षणैः। यशस्विनो महाशाला स्वाध्यायाध्ययने रताः आढ्याः कुटुम्बिनो हृष्टा वर्णाः क्षत्रदिशोत्तराः। कलौ तु धर्महेतूनां तुर्यांशो धर्महेतुभिः एधमाने क्षीयमाणो ह्यन्ते सोऽपि विनङ्क्षति। तस्मिन् लुब्धा दुराचारा निर्दया शुष्कवैरिणः दुर्भगा भूरितरसाश्च शूद्रदासोत्तरा प्रजाः। सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसंशोधितास्ते वै परिवर्तन्त आत्मनि। प्रभवन्ति यदा सत्त्वे मनोबुद्धीन्द्रियाणि च तदा कृतयुगं विद्याज्ञाने तपसि यद्रुचिः। यथा धर्मार्थकामेषु भक्तिर्भवति देहिनां तदा त्रेता रजोर्वृत्तिरिति जानीह बुद्धिमन्। यदा लोभस्त्व सन्तोषो मानो दम्भोऽथ मत्सरः कर्मणां चापि काम्यानां द्वापरं तद्रजस्तमा। यदा मायानृतं तन्द्रानिन्द्राहिंसा विषादनं शोको मोहो भयं दैन्यं सा कलिस्तामसा स्मृता। यस्मात् क्षुद्रदृशो मर्त्या क्षुद्रभाग्या महासनाः कामिनो वित्तहीनाश्च स्वैरिणस्य स्त्रियो सतीः। दस्योत्कृष्टा जनपदा वेदा पाखण्डदूषिताः राजानस्य प्रजाभक्षा शिष्णोदरपरा द्विजाः। अव्रता बटवो शोचौ भिक्षवस्य कुटुम्बिनः तपस्विनो ग्रामवासा न्यासिनो अत्यर्थलोलुपाः। ह्रस्वकाया महाहारा भूर्यत्पत्या गतिर्यः सस्वत्कटुकभाषिण्यश्चौर्यमायोरुसाहसाः। पणिष्यन्ति वै क्षुद्रा किराटाः कूटकारिणः अनापद्यपि मत्स्यन्ते वार्तां साधु जुगुप्सिताम्। पतिं त्यक्षन्ति निर्द्रव्यं भृत्या अप्यखिलोत्तमं भृत्यं विपन्नं पतया कौलं काशापयस्वनीः। पितृभ्रातुर्सुहृज्ञातीन् हित्वा सौरथसौहृदाः ननान्यदृश्यालसंवादादीनाश्रयणा कलौ नराः। शूद्राः प्रतिगृहीष्यन्ति तपोवेशोपजीविनः धर्मं वक्ष्यन्ते धर्मज्ञा अधिरुह्योत्तमासनं। नित्यम् उद्विग्नमनसो दुर्भिक्षकरकर्षिताः निरन्ये भूतले राजन्नावृष्टिभयातुराः। वासो अन्नपानशयनव्यवायस्नानभूषणैः हीना पिशाच सन्दर्शा भविष्यन्ति कलौ प्रजाः। कलौ कीडिकेऽप्यर्थे विग्रहे त्यक्तसौहृदाः
त्यक्ष्यन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजा स्थविरो पितरावपि पुत्रान् सर्वार्धकुशलान् क्षुद्राः शिष्णोदरं भराः कलौ न राजगतां परं गुरुं त्रिलोकनाथानतपादपङ्कजं प्रायेण मर्त्या भगवन्तमच्युतं यक्षन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाणयातुरापतस्खलन् वा विवशो गृह्णन् पुमान् विमुक्तकर्मार्गलोत्तमां गतिं प्राप्नोति यक्षन्ति न तं कलौ जनाः पुंसां कलिकृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति चित्तस्थो भगवान् पुरुषोत्तमः श्रुता संकीर्तितो ध्याता पूजितश्चादृतोऽपि वा नृणां धुनोति भगवान् हृतस्थो जन्म आयुता शुभं यथा हेम्नि स्थितो बहिर्निर्दुर्वणं हन्ति धातुजम् एवम् आत्मगतो विष्णुर्योगिनां शुभाशयम् विद्यातपः प्राणनिरोधमैत्रीतीर्थाभिषेकव्रतदानजप्यैः नात्यन्तशुद्धिं लभतेऽन्तरात्मा यथा हृदिस्थे भगवन्त्यनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमाणो ह्यवतिस्ततस्ततो यासि परां गतिं म्रियमाणैरभिधेयो भगवान् परमेश्वरः आत्मभावं नयत्यङ्गं सर्वात्मा सर्वसंश्रयः कलेर्दोषनिधे राजन्नस्ति एको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते यद्ध्यायतो विष्णुर्त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलो तद्धरिकीर्तनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे तृतीयोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ चतुर्थोऽध्यायः। श्रीशुकुवाच कालस्ते परमाणुवादिर्परार्धवाधिर्प कथितो युगमानं चाशृणु कल्पलयावपि चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते सा कल्पो यत्र मनवश्चतुर्दश विशाम्पतेः तदन्ते प्रलयस्तावान् ब्राह्मीं रात्रिरुदाहृताः त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिका प्रोक्ता प्रलयो यत्र विश्वसृक् शेते अनन्तासनो विश्वम् आत्मसात्कृत्य चात्मभूः द्विपरार्धे त्वतिक्रान्ते ब्रह्मणा परमेष्ठिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु संघातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्ये ह्यन्योन्यं भक्ष्यमाणा क्षुधार्दिताः क्षयं यास्यन्ति शनकैकालेनोपद्रुता प्रजाः सामुद्रं दैहिकं भौमं रसं सामर्तघोरैः रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति तथा संवर्तो वह्निर्सङ्कर्षणमुपोत्थिता दैयत्यनिलवेगोत्था शून्यान् भूविवरान्नथ उपर्यधा समन्ताक्ष शिखाभिर्बहिर्सूर्ययोः दहिमानं विभात्यन्यं दग्धगोमयपिण्डवत् तथा प्रचण्डपवनो वर्षाणामधिकं शतम् परासां वर्तको वाति धूम्रं खं रजसावृतं ततो मेघकुलान्यं चित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति नन्दन्ति रभसस्वनैः तत एकोदकं विश्वं ब्रह्माण्डविवरान्तरं
तदा भूमेर्गन्धगुणं ग्रसन्त्यापौतप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपां रसमतो तेजस्तालीयन्ते यथ नीरसाः ग्रसते तेजसो रूपं वायुस्तद्रहितं तदा लीयते चानिले तेजो वायोः खं ग्रसते गुणं स वै विकतिखं राजन् ततस्य नभसो गुणं शब्दं ग्रसति भूतादिर्नभस्तमनुलीयते तैजसश्चेन्द्रियाण्यं देवान् वैदिको गुणैः महान् ग्रसत्यहङ्कारं गुणाः सत्त्वादयश्च तं ग्रसते आव्याकृतं राजन् गुणान् कालेन चोदितं न तस्य काला अवयवे परिणामादयो गुणाः अनाद्यनन्तमव्यक्तं नित्यं कारणम् अव्ययम् न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयोमि न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्न जागरन्नश्च तत् सुसुप्तं न खं चलम्बूरनिलो निरुकः संसुप्तवक्षून्यवदत्प्रतर्क्यं तन्मूलभूतं पदमामनन्ति लया प्राकृतो हेस पुरुषा व्यक्तयोर्यदा शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुताः बुधेन्द्रियेन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयं दृश्यत्वाव्यतिरेकाभ्यामाद्यन्तवद्वस्तुवत् दीपश्चक्षुस्य रूपं च ज्योतिषो न पृथक् भवेत् एवं धीः खानिमात्रास्य नास्योरन्यमादृतात् बुद्धिर्जागरणं स्वप्नसुषुप्तिरिति चोच्यते मायामात्रमिदं राजन्नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वं वयव्युदयाप्ययात् सत्यं ह्य अवयवः प्रोक्ता सर्व अवयविनामिह विनार्थेन प्रतीयेरन्पटस्येवाङ्गः तन्तवः यत् सामान्य विशेषाभ्यामुपलभ्येत सभ्रमः अन्योन्यापाश्रयात् सर्वं माद्यन्तवद्वस्तु यत् विकारः ख्यायमानोऽपि प्रत्यगात्मानमन्तरा न निरूप्योऽस्त्यणुरपि स्याच्चेचित् समात्मवत् न हि सत्यस्य नानात्वमविद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद्व्यज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीयते निर्विक्रियाभिर्व्यवहारवर्तमसु एवं वशोभिर्भगवान् दोक्षजौ व्याख्यायते लौकिकवैदिकैर्जनैः यथा घनोर्कप्रभोर्कदर्शितो हर्कांशभूतस्य चक्षुस्तमः एवं त्वहं ब्रह्मगुडस्तदीक्षतो ब्रह्मांसकस्यात्मन आत्मबन्धनः घनो यदार्कप्रभवो विदीर्यते चक्षुस्वरूपं रविमीक्षते तदा यदा ह्यहङ्कारोपाधिरात्मनो जिज्ञासया नश्यति तर्ह्यनुस्मरेत् यदैवमेतेन विवेकहेतिना मया अहङ्करणात्मबन्धनं छित्त्वा च्युतात्मानुभवोऽवतिष्ठिते तमाहुरात्यन्तिकमङ्गं सम्प्लवं नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्तिः प्रलयावेके सूक्ष्मज्ञा सम्प्रचक्ष्यते
तोजवेनासूर्यमाणस्य नित्यदा परिणामिनामवस्थास्था जन्म प्रलयहेतवः अनाद्यन्त्यवतानेन कालेनेश्वरमूर्तिना अवस्था नैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकस्यैव तथा प्राकृतिको लयः आत्यन्तिकस्य कथितः काल्यस्य गतिरीदृशी एता कुरु श्रेष्ठ जगद्विधातुर्नारायणस्याखिलसत्त्वधाम्नः लीलाकथास्ते कथिता समासतः कार्स्तेन्यनाजोऽप्यभिधातुमीशा संसारसिन्धुमतिदुस्तरमुत्तितीर्षोर्नानप्लयो भगवतः पुरुषोत्तमस्य लीलाकथारसनिसेवनमन्तरेण पुंसो भवेद् विविधदुःखदवार्धितस्य पुराणसंहितामेतां ऋषिनारायणोऽव्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सः सा वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीता संहितां वेदसंहिताम् एतां भक्ष्यत्यसौ सूत ऋषिभ्यो नमिसालये दीर्घसत्रे कुरुश्रेष्ठ सम्पृष्टः शौनकादिभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे चतुर्थोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ पंचमोऽध्याय। श्री शुक उवाच अत्रानुवर्ण्यते क्षीणं विश्वात्मा भगवान् हरिः यस्य प्रासादजो ब्रह्मा रुद्रक्रोधसमुद्भवा त्वं तु राजन्मरिष्येति पशुबुद्धिमिमां जहि न जातः प्राग्भूतोऽद्य देहवत्त्वं न नङ्क्ष्यसि न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान् बीजाङ्कुरवद् देहाद्यव्यतिरिक्तो यथा नलः स्वप्ने यथा शिरच्छेदं पञ्चत्वाद्यात्मनः स्वयं यस्मात् पश्यति देहस्य तत् आत्म्या ह्यजोऽमरः घटे भिन्ने यथाकाश आकाशा स्याद् यथा पुरा एवं देहे मृते चैव ब्रह्म सम्पद्यते पुनः मनः सृजति वै देहान् गुणान् कर्माणि चात्मनः तन्मनः सृजते माया ततो जीवस्य संश्रितिः स्नेहाधिष्ठानवर्त्यग्निर्संयोगो यावदीयते ततो दीपस्य दीपत्वमेवं देहकृतो भवः रजः सत्त्वतमो वृत्त्या जायते यत् विनश्यति न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्तयो परः आकाशैव चाधारो ध्रुवोऽनन्तोपमस्तथा एवमात्मानमात्मस्थमात्मानैवामृषप्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचित्तया चोदितो विप्रवाक्येन न त्वां दक्ष्यति तक्षका मृत्तयो नोपधक्ष्यन्ति मृत्यूनां मृत्युमीश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन्नात्मात्मन्याधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विषाननैः न द्रक्ष्यसि सशीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथात्मा पृष्टवान् नृप हरेर्विश्वात्मनश्चेष्टां किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे ब्रह्मोपदेशो नाम पंचमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ षष्ठोऽध्यायः। सूत उवाच एतन्निशम्य मुनिना भीतं परीक्षित्
व्यासात्मजेन निखिलात्मदृशा समेन तत्पादमूलम् उपसृत्य न तेन मूर्धा बन्धाजलिस्तमिदमाह स विष्णुरातः राजोवाच सिद्ध्योऽस्मिन् अनुगृहीतोऽस्मि भवता करुणात्मना श्रावितो यच्च मे साक्षात् नादिनिधनो हरिः नाति अद्भुतमहं मन्ये महतामच्युतात्मनाम् अज्ञेषु तापतप्तेषु भूतेषु यदनुग्रह पुराणसंहितामेतां श्रोस्म भवतो वयं यस्यां खलुत्तमश्लोको भगवाननुवर्ण्यते भगवंस्तक्षकादिभ्यो मृत्युभ्यो न विवेम्यहं प्रविष्टो ब्रह्मनिर्वाणं भयं दर्शितं त्वया अनुजानीह मां ब्रह्मन् वाचं यक्षामधोक्षजे मुक्तकामाशयं चेतः प्रवेश्य विसृजाम्यसून् अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं सोतवाच इत्युक्तस्तमनुज्ञाप भगवान् बादरायणी जगाम भिक्षुभिः साकं नरदेवेन पूजितः परीक्षितपि राजर्षिरात्मन्यात्मानमात्मना समाधाय परं दध्यावस्पन्दासुर्यथा तरु प्राकुले बहिरस्यासीनोऽङ्गाकुलोदङ्मुखः ब्रह्मभूतो महायोगी निसङ्गच्छिन्न संशया तक्षकाब्रहीतो विप्रा क्रुद्धेन द्विजसूनुना हन्तु कामो नृपं गच्छन् ददर्श पतिकश्यपम् तं तर्पयित्वा द्रविणनिर्वृत्य विषहारिणं द्विजरूपप्रतीक्षन्नः कामरूपो वद सन्नृपं ब्रह्मभूतस्य राजर्षे देहो वहिर्गरलाग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनां हाहाकारो महानासीद् भुवि गेदिक्षु सर्वथा विस्मता ह्यभवन् सर्वे देवासुरनरादयः देवदुन्दुभयो ने दुर्गन्धर्वाप्सरसो जगुः बभ्रसु पुष्पवर्षाणि विबुधाः साधुवादिनः जन्मेजयः स्वपितरं श्रुत्वा तक्षकभक्षितं यथा जुहाव संक्रुद्धो नागान् सत्रे सह द्विजैः सर्पसत्रे समिधाग्नौ दह्यमानान् महोरगान् दृष्टेन्द्रं भयसंविघ्नस्तक्षका शरणं ययौ अपश्यंस्तक्षकं तत्र राजा पारीक्षितो द्विजान् उवाच तक्षकः कस्मान् दह्येतोरगाधमा तं गोपायति राजेन्द्र सक्ना शरणं मागतं येन संस्तंभितः सर्पस्तस्मान्नाग्नौ पतत्यसौ पारीक्षितीति श्रुत्वा प्राहर्तिज उदारधीः सहेन्द्रस्तक्षको विप्रा नाग्नौ किमिति पात्यते तच्छ्रुत्वा आजुः विप्रा सहेन्द्रं तक्षकं मुखे तक्षकासु पतच्छेह सहेन्द्रेण मरुत्वता इति ब्रह्मोदिताक्षेपैः स्यास्थानानीन्द्रे प्रचालिता बभूव सम्भ्रान्तमतिः स विमानः स तक्षकः तं पतन्तं विमानेन सा तक्षकम् अम्बरात् विलोक्याङ्गिरसा प्राह राजानं तं बृहस्पतिः नैष त्वया मनुष्येन्द्र वधम् अर्हति सर्पराट् अनेन पीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोर्गतिः स्वेनैव कर्मणा राजंस्ततोऽन्यो नान्यस्य प्रदाता सुखदुःखयो सर्पशौराग्निविद्युद्भ्या क्षुत्रङ्व्याध्याधिभिर्नृप
पञ्चत्वं ऋक्षते जन्तुर्भुङ्क्त आरब्धकर्म तत् तस्मात् सत्रमिदं राजन् संस्थीयेताविचारिकम् सर्पा अनागसो दग्धा जनिर्दिष्टं हि भुज्यते सूतुवाच इत्युक्ता सा तथित्याह महर्षे मारण्यन्वचा सर्पसत्रादुपरतः पूजयामास वाक्पतिं सैषा विष्णोर्महामाया बाध्यया लक्षणायया मुह्यन्तस्यैवात्मभूता भूतेषु गुणवृत्तिभिः न यत्र दम्भित्यभया विराजिता मायात्मवादे सकृदात्मवादिभिः न यद्विदादो विविधस्तदाश्रयो मनश्च सङ्कल्पविकल्पवृत्तिः यत् न यत्र सृज्यं सृजतो भयं परं श्रेयश्च जीवश्रीभिरन्वितस्त्वहं तदेतुत्सादितबाध्यबाधकं निषिध्य चोर्मिन् विरमेत् स्वयं मुनिः परं पदं वैष्णवमामनन्ति तद्यन्नेति नेत्येतदुत्तिष्ठवा विसृज्यतौरात्मयनन्यशौर्यदाहृदोपगुह्यावसितं समाहितैः तैतदक्षत्र एतदधिगच्छन्ति विष्णोर्यत् परमं पदम् अहं ममेति दौर्जन्यं न येषां देहगेहजम् अतिवादांसि ततिक्षेत नावमन्येत कञ्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय कुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहितां मध्यगामिमां सौनकुवाच पैलादिभिर्व्यासशिष्यैर्वेदाचार्यै महात्मभिः वेदाश्च कतिधा व्यस्ता एतत् सौम्याभिदेहिनः सोतुवाच समाहितात्मनो ब्रह्मणा परमेष्ठिनः हृद्याकाशाद्भूम्नादो वृत्तिरोधाद्विभाव्यते यदुपासनया ब्रह्मन् योगिनो मलमात्मनः द्रव्यक्रियाकारकाख्यं धूत्वा यान्त्यपुनर्भवम् ततोऽभूत्त्रिवृदोङ्कारो यो अव्यक्तप्रभवः स्वराट् यत् लिङ्गं भगवतो ब्रह्मणः परमात्मना शृणोति यैवं स्फुटं सुप्तश्रोत्रे च शून्यदृक् येन वाग्व्यज्यते यस्य व्यक्तिराकाश आत्मना स्वधाम्नो ब्रह्मणः साक्षात् वाचकः परमात्मनः सः सर्वमन्त्रोपनिषद एतत् बीजं सनातनं तस्य संश्रयो वर्णा आकाराद्या भृगुद्वः धार्यन्ते ऐश्रयो भावा गुणनामार्थवृत्तयः ततोऽक्षरसमाम्नायं सृजत भगवानजः अन्तस्थोस्म स्वरस्परसरस्वदीर्घादिलक्षणं तेनासौ चतुरो वेदांसतुर्भिर्वदनर्विभो सव्याहृतिकान् सोङ्काराश्चातुर्होत्रविवक्षया पुत्रानध्यापयत्तांस्तु ब्रह्मर्षीन् ब्रह्मकोविदान् ते तु धर्मोपदेष्टारः स्वपुत्रे व्यासमादिशन् ते परम्परया प्राप्तास्तक्तशिष्यै धृतव्रतैः चतुर्युगेष्वथ व्यस्ता द्वापरादौ महर्षिभिः क्षीणायुषः क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयो व्यसन् हृदि स्थाच्युतचोदितः अस्मिन्नप्यन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्मेशाद्रिर्लोकपालैर्याचितो धर्मगुप्तये पाराशरात् सत्यवत्याम् अंशांशकलया विभु अवतीर्णो महाभाग वेदं चक्रे चतुर्विधम्
ऋगथर्वयजुसाम्नां राशीनुद्धूतवर्गशः चतस्रः संहिताश्चक्रे मन्त्रैर्मणिगणा इव तांसां च चतुरः शिष्यान् उपाहूय महामतिः एकैकां संहिता ब्रह्मन्नेकैकस्मै ददौ विभुः। पैलाय संहितामाद्यां बहवृक्षाख्यामुवाचः वैशम्पायन संज्ञाय निगदाख्यं यजुर्गणम् साम्ना जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्वाङ्गिरसीनाम्न स्वशिष्याय सुमन्तवे पैलाः स्वसंहितामुचे इन्द्रप्रमितये मुनिः भास्कलाय चासोऽप्याह शिष्येभ्यः संहिताः स्वकाम्। चतुर्धाव्यस्य बोध्याय याज्ञवल्क्याय भार्गव पाराशरायाग्निमित्रे इन्द्र प्रमितिरात्मवान् अध्यापयत् संहितां स्वाम माण्डूक्येयं ऋषिं कविम् तस्य शिष्यो देवमित्रासौभर्यादिभ्यवूचिवान् साकल्यस्य तत्सुता स्वाम तु पञ्चधाव्यस्य संहितां वाच्यमुदगलशालीय गोखल्यशिशिरे स्वधात् जातु कर्णस्ततक्षिस्यः सन्निरुक्तां सुसंहितां बलाक्पैजवैतालविरजेभ्यो ददौ मुनिः बाष्कलिः प्रतिशाखाभ्यो भालखिल्याख्यसंहितां चक्रे वालायनिर्भज्याकासारश्चैव तां ददौ भाव्रचा संहिता हृता एभिर्ब्रह्मर्षिभिर्धृताः क्षुत्रैव छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायन शिष्या वै चरका अध्वर्यो भवन् यच्चेरुब्रह्महत्याहं क्षपणं सुरो स्वगुरोवृतं याज्ञवल्क्यस्य तक्षस्य आहो भगवन् कियत् चरितेनाल्पसाराणां चरिष्येऽहं सुदुश्चरम् इति युक्तो गुरुरप्याह कुपितो याह्वलं त्वया विप्रावमन्त्राशिष्येण मदधीतं त्यजास्युतिः देवरात् सुतासोऽपीक्षरित्वा यजुषां गणं ततो गतोऽथ मुनयो ददृशुस्तान् यजुर्गणान् यञ्जूंस्थितितरा भूत्वा तल्लोलुपतया ददुः तैत्तिरीया इति यजुः शाखा आसन सुपेशला याज्ञवल्क्यस्ततो ब्रह्मन् छन्दांसे अधिगवेशयन् गुरुर्विद्यमानानि सुपतस्थेऽर्कमीश्वरं याज्ञवल्क्य उवाच ओम नमो भगवते आदित्याय अखिलजगतात्मात्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानामन्तर्हृदयेषु बहिरपिशाकाशैवोपाधीनामभ्यधीयमानो भवानेकैव क्षणलवनिमेष अवयोपिचित संवत्सर गणेनापामादानि विसर्गाभ्यामिमां लोकयात्रामनुवहति यदुहवाव विबुधर्षभ सवितरदस्तपत्यनुसमन महर्हराम्नाय विधिनोपतिष्ठमाना नामखिलदुरितवृज्जीर्णबीजावभर्जन भगवता समविधीमहि तपनमण्डलं
या इव वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियसुगणाननात्मना स्वयम् आत्मानमन्तर्यामी प्रचोदयति। या एवं लोकमतिकरालवदनान्धकारसंज्ञा जगद्ग्रहगिलितं व्रतकमिव विचेतनमवलोक्यानुकम्पया परमकारुणिकीक्षयैवोत्थाप्याहरहरनुशमनं श्रेयसि स्वधर्माख्यात्मावस्थाने प्रवर्तयत्ययवनि पत्रिवा साधूनां भयमुदीरयन्नटति। परति आशापालैस्तत्र तत्र कमल कोशाञ्जलिभिरुपहृतार्णा। अतः भगवंस्तव चरणनलिलयुगलं त्रिभुवनगुरुभिः वन्दितमहमयात्यां यजुः काम उपसरामीति। सूतुवाच एवं विस्तुतः सः भगवान् वायुरूपधरो हरिः यञ्जूष्यात्मयामानि मुने अदाद प्रसादितः। यजोभिर्करोक्षाखादशपक्षशतैर्विभो जगृहुर्वाजसन्न्यस्ता काण्डमाद्यन्दिनादयः। जैमिने सामगस्यासीत् सुमन्तुस्तनयो मुनिः शृण्वास्तु तत्सुतस्ताभ्याम् एकैकां प्राह संहितां। सुकर्मा चापि तच्छिष्यः सामवेदतरुर्महान् सहस्रसंहिताभेदं चक्रे साम्नां ततो द्विजः। हिरण्यनाभा कौसल्या पौष्यञ्जिष्य सुकर्मणा शिष्यो जग्रहतुश्चान्ये आवन्त्यो ब्रह्मवित्तमः। उदीच्या सामगाः शिष्या आसन् पञ्चशतानि वै। पौष्यञ्जावन्त्योश्चापि तांस प्राच्यान् प्रचक्षते। लौगाक्षिर्माङ्गलिकुल्याः कुसीदाः कुक्षिरेव च। पौष्यञ्जशिष्या जगृहुः संहितास्ते शतं। कृतो हिरण्यानाभस्य चतुर्विंशतिसंहिताः। शिष्यः ऊचे स्वशिष्येभ्यः शेषा आवन्त्यात्मवान्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे वेदशाखाप्रणयनं नाम षष्ठोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ सप्तमोऽध्यायः। सूतुवाच अथर्वविदुषुमन्तश्चु शिष्यमध्यापयत् स्वकाम्। संहितासु पथ्याय वेददर्शाय चोक्तवान् सौक्लायिनी ब्रह्मबलिमोर्दोषो पिप्लायनि। वेददर्शस्य शिष्यास्ते पथ्यशिष्यानथो शृणु। कुमुदः शुनको ब्रह्मञ्जाजलिश्चाप्यथर्ववित् बभ्रुशिष्यो अथाङ्गिरसा सैन्ध्यवायुनेव च। अधीयेतां संहिते देवे सावर्ण्याद्यास्तथा परे। नक्षत्रकल्पः शान्तिश्च कश्यपाङ्गिरसादयः। एते अथर्वणाचार्या शृणु पौराणिकान् मुने। त्रय्यारुणिः कश्यपस्य सावर्णेर्कृतवृणः। वैशम्पायनहारितौ षड्वै पौराणिका इमे। अधीयन्ते व्यासशिष्यात् संहितां मत्पितुर्मुखात्। एकैकामहमेतेषां शिष्या सर्वासमध्यगाम्। कश्यपोऽहं च सावर्णी रामशिष्योऽकृतवृणः। अधीमहि व्यासशिष्याश्चतस्रो मूलसंहिता। पुराणलक्षणं ब्रह्मर्षिभिर्निरूपितं। शृणुष्य बुद्धिमाश्रित्य वेदशास्त्रानुसारता। सर्गो वस्यास्तविसर्गस्य वृत्तिरक्षान्तराणि च।
वंशो वंशानुचरितं संस्था हेतुरपाश्रया दशभिर्लक्षणैर्युक्तं पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभान् महत्तस्त्रवृतोऽहमः भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानामेतेषां वासनामयः विसर्गोऽहं समाहारो बीजाद् बीजं चराचरम् वृत्तिर्भूतानि भूतानां चराणां चराणि च कृतास्वेन नृणां तत्र कामाचोदनयापि वा रक्षा अच्युतावतारेह विश्वस्यानुयुगे युगे तेऽङ्गमर्त्यशीर्देवेषु हन्यन्ते यस्त्रयीद्विषः मनमन्तरं मनुर्देवा मनपुत्राः सुरेश्वराः ऋषयोऽंशावतारश्च हरेः षड्विधमुच्यते राज्ञां ब्रह्मप्रसूतानां वंशत्रयकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्च ये नैमित्तिकः प्राकृतिको नित्यम् आत्यन्तिको लयः संस्थेति कविभिः प्रोक्ता चतुर्धास्य स्वभावतः हेतुर्जीवस्सु सर्गादेर्विद्या कर्मकारकः यं चानुशयनं प्राहुरव्याकृतं मुता परे व्यतिरेकान्वयो यस्य जाग्रत्स्वप्नसु सुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिष्वपाश्रया पदार्थेषु यथा द्रव्यं सन्मात्रं रूपनामसु बीजाति पञ्चतान्तासु ह्यवस्थासु युतायुतं विरमेत यदा चित्तं हित्वा वृत्तित्रयं स्वयं योगेन वा तदात्मानं वेदेहाया निवर्तते एवं लक्षणलक्ष्याणि पुराणानि पुराविदः मुनियो अष्टादश प्राहो क्षुल्लकानि महान्ति च ब्राह्मं पाद्यं वैष्णवं च शैवं लैङ्ग्यं सगारूढं नारदीयं भागवतं आग्नेयं स्कान्दसङ्गीतं भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं सवामनं वाराहं मात्सं कौर्मं च ब्रह्माण्डाख्यामिति त्रिषट् ब्रह्मन्निदं समाख्यातं शाखाय प्रणयनं मुनेः शिष्यप्रशिष्याणां ब्रह्मतेजो विवर्धनम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे सप्तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय, उमापति महादेव जी की जय, पवन सुत हनुमान जी की जय। जय जय श्री सीताराम।